राज्यं ग्रीष्म ईदम शरद्धभिः तं यज्ञबर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजयन्त साध्यारुषयश्च जे। ॐ तस्माद्यज्ञा सर्वभूतः समृतपृषदाज्यं पशुं तांश्चक्रे वायव्यां नारण्यान् ग्राम्याश्च जेः। तस्माद्यज्ञा सर्वभूतः रुच सामानि जगिरे छन्दागुंसि जगिरे। तस्माद्यजुस्तस्माज्जायतः तस्माद् अश्वा अजायन्त ये केचोभयादतः गावो जज्ञिरे। तस्मात् तस्माज्जाता अजावयः यत पुरुषं यतदुः कतिधाव्य कल्पयन् मुखं किमस्य को वा भूकावुरूपाद उच्यते। ब्राह्मणस्य मुखं आसीद् बाहो राजन्यः कृतः पुरु तदस्य चतुर्विश्यं पद्भ्यां शूद्रो अजायतः। चन्द्रमा मनसो जात चक्र सूर्यो अजायतः मुख्यादित्रिश्चाग्निश्च प्रणद्वायुरजायतः। ॐ नाभ्याम् आसेदन्तरिक्षं शिश्नोद्यौः समवर्ततः पद्भ्यां भूमेति ससोत्रात् तथा लोकान् अकल्पयन्। ॐ सप्तास्यासन्नपरिदयस्त्रे सप्तसमितकृताः देवा यद् यज्ञं तन्वानाम् अवघ्नं पुरुषं पशुः जगेन यज्ञं मययन्त देवास्तानि धर्माणि प्रथमान्यसन्न तेह नाकं महिमान स्वतन्त्र यत्र पूर्वे सद्या सन्ति देवाः। हरिः ॐ अद्भ्यः समृतपृथिव्यैरसार्च विश्वकर्मणः समवर्तदागे तस्य त्वष्टा विदधः ध्रुवमिति तन्मर्तस्य माजानमग्रे देवत्वमेति महान्तं पुरुषं जातमग्रे।